नाटक अलङ्कार व्याकरणादीनां पाठ्ययोजना। अष्टत्रीणे एकं विद्यालयस्य नाम, द्वे दिनाङ्क, त्रीणि अवधिः, चत्वारि अन्तरं, पञ्च विषयः गद्यशिक्षण, षट् छात्राध्यापकस्य नाम, सप्त कक्षा, अष्ट छात्रसङ्ख्या, नव वासर, एकं शून्यं प्रकरणम्, एकम् एकं पाठ्यविषयः, एकं द्वे छात्राणामध्यायुः, क गद्यशिक्षण, एकं सामान्योद्देश्यानि हि स्तरानुसारेण सामान्य गद्यशिक्षणस्योद्देश्यानि प्रदेयुः, द्वे विशिष्टोद्देश्यानि हि एकं नूतनशब्दानां परिचयः, व्याकरणांशानां ज्ञानं, विचार विश्लेषणं, बोधनोपकरणानि पुस्तकं, श्यामफलकं, सुधाखण्डं, मार्जनी, सूचिकादण्डः, कथाविषयप्रतिपादकं चित्रम् इत्यादि। त्रीणि सहायकोपकरणानि श्यामपटः, सुधावर्तिका, मार्जनी, सङ्केतयष्टिः, वेष्टनफलकं, चित्रं, दृश्यश्रव्यविशिष्टोपकरणानि। चत्वारि प्रस्तावनाः, पूर्वज्ञानमाश्रित्य परीक्ष्यमाणाः प्रश्नाः एवं च समस्यात्मकप्रश्नाः प्रष्टव्याः, तथा च नूतनपाठस्य समन्वयः सम्पादनीयः। अर्थात् उद्देश्यकथनेन गद्यपाठस्य उद्घोषः करणीयः। पञ्च आदर्शवाचनं, पाठितगद्यपाठस्य स्पष्टोच्चारणपूर्वकम् अध्यापकेन उचितभावसहितेन आदर्शवाचनं करणीयम्। षट् अनुवाचनं, छात्रैः आदर्शवाचनस्य अनुवाचनं करणीयम्। सप्त अशुद्धिसंशोधनम्, अध्यापकः अनुवाचनसमये छात्रैः अशुद्धोच्चारितशब्दान् श्यामपटे लिखित्वा व्यष्टिरूपेण सामूहिकरूपेण च शुद्धोच्चारणाभ्यासं कारयति। अष्ट काठिन्यनिवारणं, शिक्षकः गद्यांशे आगतानां कठिनशब्दानाम् अर्थविविध विधिभिः प्रविधिभिश्च छात्रान् पृच्छते। उद्बोधनविधेः एकं वस्तुप्रदर्शनं, द्वे प्रत्यक्षक्रिया अभिनयादि, त्रीणि प्रतिकृतिः, इन्द्रियार्थसन्निकर्षजन्यज्ञानं प्रत्यक्षं, प्रतिकृतिभिः आश्रम वन नदी पर्वत प्रपादीनां शब्दानामर्थस्पष्टीकरणे सारल्यं भवति। चत्वारि चित्ररेखाचित्रमानचित्रादयः दर्शयित्वा शब्दानामर्थज्ञापने सौविध्यं भवति। नव विषयबोधनम्, अध्यापकः पाठस्य स्पष्टीकरणाय सम्यक् अवबोधाय च गद्यांशेन सम्बद्धान् सरलप्रश्नान् छात्रान् पृच्छेत्। एकं शून्यं रिक्तस्थानपूर्तिः, कोष्ठाके प्रदत्तानां शब्दानाम् उचितरूपं चित्वा रिक्तस्थाने लिखत। एकम् एकं सारांशकथनम्, अध्यापकः गद्यपाठस्य विस्तृतं व्याख्यानं कृत्वा तस्य सारांशं संक्षेपेण प्रस्तौति। छात्रानपि संस्कृते मातृभाषायां वा कथयितुं प्रेरयति। एकं द्वे विचारविश्लेषणात्मकपुनरावृत्तिप्रश्नाः, शिक्षकः गद्यांशे आगतान् क्लिष्टभावान् स्पष्टयितुं विचारविश्लेषणात्मकप्रश्नान् छात्रान् पृच्छते। तेषां समाधाने छात्राणां साहाय्यमपि करोति। यथा ज्ञानात्मकप्रश्नाः, द्वे अवबोधनात्मकप्रश्नाः, त्रीणि विचारविश्लेषणात्मकप्रश्नाः, चत्वारि सौन्दर्यानुभूतिप्रश्नाः, पञ्च पुनरावृत्तिप्रश्नाः, एकं त्रीणि मौनवाचनम्, अध्यापकः छात्रान् मौनवाचनाय निर्दिशते। मौनवाचनस्य जीवने अत्यधिकं महत्त्वं विद्यते। साहित्यस्य अवबोधनं, पठनम्, आत्मसात्करणं मौनवाचनेन एव कर्तुं शक्यते। मौनवाचनात् परम् अज्ञातांशान् प्रष्टुं सूचनां ददाति। एकं चत्वारि कक्षाकार्यं, वाक्यप्रयोगादिकार्य करणीयम्। एकं पञ्च गृहकार्यं, लब्धस्य ज्ञानस्य उपयोगः, रचनाकौशलस्य विकासः करणीयः। एकं षट् मूल्याङ्कनं, प्रत्येकं सोपाने साधनीयानामुद्देश्यानां सिद्धेः ज्ञानाय मूल्याङ्कनं कर्तव्यम्। वस्तुनिष्ठप्रश्नद्वारा छात्राणां विषयज्ञानं, तात्कालिकस्मृतिः, अल्पकालिकस्मृतिश्च परीक्ष्यते। एकं मूल्याङ्कनेन ज्ञायते यत् उद्देश्यानां प्राप्ति अभवत् न वा इति। द्वे अध्यापकः समुचितम् उपचारात्मकम् अनुदेशनं दातुं शक्यते। त्रीणि मूल्याङ्कनेन शिक्षणविधिनां प्रविधिनां च उपादेयता न्यूनता च ज्ञाता भवति। चत्वारि छात्राणां व्यवहारपरिवर्तनानां परीक्षणं भवति। पञ्च मूल्याङ्कनप्रक्रियायां मानदण्डः निर्धारणं परीक्षायाः महत्त्वपूर्णकार्यं भवति। गद्यवदेव पाठयोजना भवति, किन्तु वाचने व्याख्याने च द्वन्द्वो भवति। यथा न उपाख्य